हिरण्यवर्णाम् हरिणीम् सुवर्णरजतस्रजाम् चन्द्राम् हिरण्मयीम् जातवेदो म आवह ताम् जातवेदो लक्ष्मीमनपगाविनी यस्याम् हिरण्यम् विन्दे जङ्गामश्वम् पुरुषानहम् अश्वपूर्वाम् रथमध्याम् हस्तिना आदप्रबोधिनी श्रियम् देवीमुपह्वगे श्रीर्मा आ ोऽस्मिताम् हिरण्यप्राकारामार्द्राञ्ज्वलन्तीम् तृप्ताम् तर्पयन्ती पद्मे स्थिताम् पद्मवर्णान्तामिहो बह्वजे श्रियम् चन्द्राम् प्रभासाम् यशसाज्वलन्तीम् श्रियम् लोके देवजुष्टामुदाराम् ताम् ीं शरणमहम् प्रपद्ये लक्ष्मीर्मेनश्य दान् त्वाम् वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुगन्तुमाजान्तराजाश्च वाच्या ह अलक्ष्मीः मान्दे एव सखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिम् ददातु मे क्षुत्पिपासामलाम् ज्येष्ठा